नमो नमः श्रीहरये बुद्धिदाय दयावते। नमो नमः श्रीहरये बुद्धिदाय दयावते। भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च। भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च। सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः। सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः। सम्पूजिताय भक्तौघैः सीताम्बरधराय च। सम्पूजिताय भक्तौघैः सीताम्बरधराय च। नाम्नामष्टोत्तरशतं चतुर्वर्गमभीप्सताम्। नाम्नामष्टोत्तरशतं चतुर्वर्गमभीप्सताम्। सद्यः फलप्रदं नृणां तस्य वक्ष्यामि सत्पतेः। सद्यः फलप्रदं नृणां तस्य वक्ष्यामि सत्पतेः। अस्य श्रीजनमङ्गलाख्यस्य। अस्य श्रीजनमङ्गलाख्यस्य। श्रीहर्यष्टोत्तरशतनामस्तोत्रमन्त्रस्य। श्रीहर्यष्टोत्तरशतनामस्तोत्रमन्त्रस्य। शतानन्दऋषिः। शतानन्दऋषिः। अनुष्टुप्छन्दः। अनुष्टुप्छन्दः। धर्मनन्दनः श्रीहरिर्देवता। धर्मनन्दनः श्रीहरिर्देवता। धार्मिक इति बीजम्। धार्मिक इति बीजम्। बृहद्व्रतधर इति शक्तिः। बृहद्व्रतधर इति शक्तिः। भक्तिनन्दन इति कीलकम्। भक्तिनन्दन इति कीलकम्। चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः। चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। अथ ध्यानम्। वर्णिवेशरमणीयदर्शनम् मन्दहासरुचिराननाम्बुजम्। वर्णिवेशरमणीयदर्शनम् मन्दहासरुचिराननाम्बुजम्। पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। श्रीकृष्णः श्रीवासुदेवो नरनारायणः प्रभुः। श्रीकृष्णः श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदैवतः। बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। ज्ञानी परमहंसश्च तीर्थकृतैर्थिकार्चितः। ज्ञानी परमहंसश्च तीर्थकृतैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपः प्रियः। क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपः प्रियः। सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः। सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। प्रशान्तमूर्तिर्निर्दोषो सुरगुर्वादिमोहनः। प्रशान्तमूर्तिर्निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। महाव्रतः साधुशीलः साधुविप्रप्रपूजकः। महाव्रतः साधुशीलः साधुविप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकारब्रह्मवर्णनः। अहिंसयज्ञप्रस्तोता साकारब्रह्मवर्णनः। स्वामिनारायणः स्वामी कालदोषनिवारकः। स्वामिनारायणः स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। कृष्णार्चास्थापनकरः कौलद्विट्कलितारकः। कृष्णार्चास्थापनकरः कौलद्विट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिरुद्ब्रह्मधाम दर्शकश्चापराजितः। अबुद्धिरुद्ब्रह्मधाम दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिः श्रितसंसृतिमोचनः। आसमुद्रान्तसत्कीर्तिः श्रितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः। पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः। प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडूर्मिविजयक्षमः। अरोषणो दीर्घदर्शी षडूर्मिविजयक्षमः। निरहं कृतिरद्रोह ऋजुः सर्वोपकारकः। निरहं कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमा स्थितिर्विनयवान् गुरुः। नियामकश्चोपशमा स्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः। अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामः सत्यवादी गुणग्राही गतस्मयः। पूर्णकामः सत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। इत्येतत्परमं स्तोत्रं जनमङ्गलसङ्गीतम्। इत्येतत्परमं स्तोत्रं जनमङ्गलसङ्गीतम्। यः पठेत्तेन पठितं भवेद्वै सर्वमङ्गलम्। यः पठेत्तेन पठितं भवेद्वै सर्वमङ्गलम्। यः पठेत् शृणुयाद्भक्त्या त्रिकालं श्रावयेच्च वा। यः पठेत् शृणुयाद्भक्त्या त्रिकालं श्रावयेच्च वा। एतत्तस्य तु पापानि नश्येयुः किल सर्वशः। एतत्तस्य तु पापानि नश्येयुः किल सर्वशः। एतत्संसेवमानानां पुरुषार्थचतुष्टये। एतत्संसेवमानानां पुरुषार्थचतुष्टये। दुर्लभं नास्ति किमपि हरिकृष्णप्रसादतः। दुर्लभं नास्ति किमपि हरिकृष्णप्रसादतः। भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसां। भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसां। योगिनीनां तथा बाल ग्रहादीनामुपद्रवः। योगिनीनां तथा बाल ग्रहादीनामुपद्रवः। अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः। अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः। अयुतावर्तनादस्य नश्यत्येव न संशयः। अयुतावर्तनादस्य नश्यत्येव न संशयः। दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत्। दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत्। गृहिभिस्त्यागिभिश्चापि पठनीयमिदं ततः। गृहिभिस्त्यागिभिश्चापि पठनीयमिदं ततः। इति श्रीशतानन्दमुनिविरचितं श्रीजनमङ्गलाख्यं श्रीहर्यष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। इति श्रीशतानन्दमुनिविरचितं श्रीजनमङ्गलाख्यं श्रीहर्यष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।